श्रीकामेश्वरस्तोत्रम्। ककाररूपाय करातपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज गुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्याशरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमञ्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करातपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज गुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्याशरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय। कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासाधरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमञ्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करात्तपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज गुणाय लक्ष्मीधवसायकाय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्याशरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासाधरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमञ्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय। तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं। ककाररूपाय करातपाश श्रिणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं। कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं। कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं। कल्याणशैलेषु धैहिराज गुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं। कल्याय बल्याशरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं। कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं। कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं। कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं। कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं। हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं। हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमज्जनानां कामेश्वरायास्तु नतिः सहस्रं। हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं। हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं। ककाररूपाय करातपाश श्रिणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं। कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं। कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं। कल्याणशैलेषु धैहिराज गुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं। कल्याय बल्याशरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके। शल्यापहर्त्रै विनतस्य तस्मै। कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः। घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय। कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं। त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय। कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे। तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय। कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय। कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय। कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय। निराकृतानेकविधामयाय। कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय। प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमज्जनानां। कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय। तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय। कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां। विना प्रयत्नं कमपीह तस्मै। कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करात्तपाश श्रेणीषु पुष्पाय कलेश्वराय। काकोदरस्त्रग्विलसद्गलाय। कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय। सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय। कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय। दारिद्र्यदावामृतवृष्टयेते। कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज गुणाय लक्ष्मीधवसायकाय। पृथ्वीरथायागमसैन्धवाय। कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्याशरसङ्घभेदे। तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रै विनतस्य तस्मै। कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः। घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय। कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं। त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय। कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे। तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय। कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय। कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय। कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय। निराकृतानेकविधामयाय। कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय। प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमज्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करातपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज गुणाय लक्ष्मीधवसायकाय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्याशरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमज्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करातपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज। गुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्या शरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमज्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करात्तपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज गुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्या शरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं। हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमज्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करातपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैः राज गुणाय लक्ष्मीधवसायकाय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्याशरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमज्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं ककाररूपाय करातपाश श्रेणीषु पुष्पाय कलेश्वराय काकोदरस्त्रग्विलसद्गलाय कामेश्वरायास्तु नतिः सहस्रं कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनीडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु नतिः सहस्रं। कराम्बुजातं हृदिमावधूत प्रवालगर्वाय दयामयाय दारिद्र्यदावामृतवृष्टयेते कामेश्वरायास्तु नतिः सहस्रं कल्याणशैलेषु धैहिराय गुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसैन्धवाय कामेश्वरायास्तु नतिः सहस्रं कल्याय बल्या शरसङ्घभेदे तुल्या न सन्त्येव हि यस्य लोके शल्यापहर्त्रैविनतस्य तस्मै कामेश्वरायास्तु नतिः सहस्रं कान्ताय शैलाधिपतिः सुतायाः घटोद्भवात्रेयमुखार्चिताय अघौघविध्वंसनपण्डिताय कामेश्वरायास्तु नतिः सहस्रं कामार एकाङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु नतिः सहस्रं कालान्तकाय प्रणतार्तिहन्त्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु नतिः सहस्रं कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु नतिः सहस्रं हतारिषटकैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु नतिः सहस्रं हतासुराय प्रणतेष्टदाय प्रभाविनिर्धूतजपासुमाय प्रकर्षदाय प्रणमञ्जनानां कामेश्वरायास्तु नतिः सहस्रं हराय ताराधिपशेखराय तमालसङ्काशगलोज्ज्वलाय तापत्रयाम्भोनिधिवाडवाय कामेश्वरायास्तु नतिः सहस्रं हृद्यानि पद्यानि विनिःसरन्ति मुखाम्बुजाद्यत्पदपूजकानां विना प्रयत्नं कमपीह तस्मै कामेश्वरायास्तु नतिः सहस्रं। श्री शृंगेरी श्री जगद्गुरो श्री सच्चिदानंद शिवाभिनव नृसिंह भारती स्वामिभिः विरचितं श्री कामेश्वर स्तोत्रं श्री शिवार्पणमस्तु। ॐ श्री शिवाय नमः।